श्रीरङ्गनाष्टकम् सुचारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्कजं शिखीशिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकं नवाम्बुदाङ्गचीकनं नमामि नन्दनन्दनं कर्णवेणुरञ्जितं गतिकरीन्द्रगञ्जितं दुकुलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्धाङ्गसौरभं पुरोविराजिकौस्तुभं स्फुरच्छ्रीवत्सलाक्षणं नमामि नन्दनन्दनं वृन्दावनासुनागरं विलासानुगवाससं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं वृचाङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनः प्रलोभनं नमामि नन्दनन्दनं चारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्कजं शिखीशिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकं नवाम्बुदाङ्गचीकनं नमामि नन्दनन्दनं कर्णवेणुरञ्जितं गतिकरीन्द्रगञ्जितं दुकुलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्धाङ्गसौरभं पुरोविराजिकौस्तुभं स्फुरच्छ्रीवत्सलाक्षणं नमामि नन्दनन्दनं वृन्दावनासुनागरं विलासानुगवाससं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं वृचाङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनः प्रलोभनं नमामि नन्दनन्दनं चारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्कजं शिखीशिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकं नवाम्बुदाङ्गचीकनं नमामि नन्दनन्दनं कर्णवेणुरञ्जितं गतिकरीन्द्रगञ्जितं दुकुलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्धाङ्गसौरभं पुरोविराजिकौस्तुभं स्फुरच्छ्रीवत्सलाक्षणं नमामि नन्दनन्दनं वृन्दावनासुनागरं विलासानुगवाससं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं वृचाङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनः प्रलोभनं नमामि नन्दनन्दनं चारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्कजं शिखीशिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकं नवाम्बुदाङ्गचीकनं नमामि नन्दनन्दनं कर्णवेणुरञ्जितं गतिकरीन्द्रगञ्जितं दुकुलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्धाङ्गसौरभं पुरोविराजिकौस्तुभं स्फुरच्छ्रीवत्सलाक्षणं नमामि नन्दनन्दनं वृन्दावनासुनागरं विलासानुगवाससं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं वृचाङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनः प्रलोभनं नमामि नन्दनन्दनं
सुचारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्कजं शिखिशिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकं नवाम्बुदाङ्गचिकनं नमामि नन्दनन्दनं कर्णवेणुरञ्जितं गतिकरीन्द्रगञ्जितं दुकुलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्ध अङ्गसौरभं पुरोविराजिकौस्तुभं स्फुरच्छ्रीवत्सलाक्षणं नमामि नन्दनन्दनं वृन्दावनासुनागरं विलासानुगवाससं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं वृचाङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनः प्रलोभनं नमामि नन्दनन्दनं श्रीनन्दनन्दनाष्टकं पठेद्यः श्रद्धान्वितः तरेद्भवाब्धिदुस्तरं लभेत् तदङ्घ्रियुक्तकम् इति श्रीनन्दनन्दनाष्टकम्।